श्री गणेशाय नमः। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां। कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनाशः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि स्त्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुरविदधति वदने मुरारेः। प्रेमत्रपाप्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया। सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम्। भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवन्तरे मधुजितः श्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः।
प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अथ श्री त्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीं
अथ श्री चंद्रघंटा स्तोत्रम्। पिंडज प्रवरारूढ़ा चंद्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चंद्रघंटेति विश्रुता। वंदे वाञ्छितलाभाय चंद्रार्धकृतशेखरां सिंहारूढ़ां दशभुजां चंद्रघंटां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलु मालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री च चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदम्। कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धाम धीं धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं सं वीं दूं ऐं वीं हंसं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं
गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्री महालक्ष्मी त्रिपुरसुन्दरी श्री जगदम्बा देव्यार्पणमस्तु। अथ श्री सूक्ताम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि स्त्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः
कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अथ श्री त्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीं अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां
नवनाथ सुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री चन्द्रघण्टा स्तोत्रम्। पिण्डज प्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलु मालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री च चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशिकमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनानाशं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीं धूम धूर्जटेः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं टं तं पं यं सं वीं दूं ऐं वीं हंसं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा
पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्री महालक्ष्मी त्रिपुर सुंदरी श्री जगदम्बा देव्यार्पणमस्तु। अथ श्री सूक्ताम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि स्त्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः
बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अथ श्री त्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे
देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम् नवमाणिक्यमकुटाम् नवनाथसुपूजिताम् नवयौवनशोभाढ्याम् वन्दे त्रिपुरसुन्दरीम् काञ्चीवासमनोरम्याम् काञ्चीदामविभूषिताम् काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री चन्द्रघण्टा स्तोत्रम्। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलु मालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री च चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीं धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी
भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं टं पं यं शं वीं दूं ऐं वीं हं शं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्री महालक्ष्मी त्रिपुरसुन्दरी श्री जगदम्बा देव्यार्पणमस्तु। अथ श्री सूक्ताम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां। कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिनाशः। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि स्त्रिः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपाप्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवी भ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम्। इन्दीवरो दर्शहोदरमिन्दिरायाः
आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री त्रिपुरसुन्दरी स्तोत्रम्। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां
षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। अथ श्री चन्द्रघण्टा स्तोत्रम्। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलु मालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री च चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशिकमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। अथ श्री सिद्धकुञ्जिका स्तोत्रम्। शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी धाम धीम धूम धूर्जटिः पत्नी
वां वीं ऊं वागधीश्वरी क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं टं टं पं यं शं वीं दूं ऐं वीं हं शं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा श्री महालक्ष्मी त्रिपुरसुन्दरी श्री जगदम्बा देव्यार्पणमस्तु। अथ श्री सूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि स्त्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कनकधारा स्तोत्रम् अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुरविदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः
विश्वामरेन्द्र पदवी भ्रमदान दक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरो दर्शहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः शन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिगहस्तिभिः कनककुम्भमुखावसृष्ट स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः अथ श्री त्रिपुरसुन्दरी स्तोत्रम् श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीं शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीं सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीं पद्मालयां पद्महस्तां पद्मसम्भवसेवितां
पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीं पञ्चबाणधनुर्बाणो पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीं षट्पुण्डरीकनिलयां षडाननसुतामिमां षट्कोणान्तः स्थितां वन्दे देवीं त्रिपुरसुन्दरीं हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम् अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीं नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीं काञ्चीवासमनोरम्यां काञ्चीदामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम् अथ श्री चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्जनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गगदा त्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री च चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् रहस्यं शृणु वक्ष्यामि शैवेशिकमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यं कदाचन। अथ श्री सिद्धकुञ्जिका स्तोत्रम् शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धित् कुञ्जिकास्तोत्रमुत्तमम् अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुस्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका
क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चेचा भयदा नित्यं नमस्ते मन्त्ररूपिणी। धाम धीम धूम धूर्जटिः पत्नी वां वीं ऊं वागधीश्वरी। क्रां क्रीं क्रूं कुञ्जिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं टं पं यं सं वीं दूं ऐं वीं हंसं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां शीं शूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिः अरण्ये रोदनं यथा। श्री महालक्ष्मी त्रिपुरसुन्दरी श्री जगदम्बा देव्यार्पणमस्तु।